ओम द्वारेशः नवरन्ध्रगारदयुगो गणेशो मनः शब्दाद्या गुरवः समीरदशकं वादहारशक्त्यात्मकं चिद्देवोऽथ विमर्शशक्तिसहितः स्वागुण्यमङ्गावलि लोकेशाः करणानि यस्य महिमा तं नेत्रनाथं स्तुमः। नेत्रतंत्रं भवतां पार्श्वे वर्तते के.वी. कृष्णन् महाभाग। ये द्वारका ये किं दिवाकर जी जी स्वामी चरण। नेत्रतंत्रम् इदानीम् अहं विद्यापीठाध्ययनं प्रति गच्छामि। मार्गे प्राप्स्यामि। पंचमोधिकारः श्राव्यते। नेत्रोद्युतः अभिषिञ्चन्ति भुक्तिमुक्तये महतोज स्वपुः परिश्रुतैः अस्माभिः अभिषेक पर्यन्तम् अधीतम्। अद्य राज्ञाम् अभिषेकः कथं भवति तद्वक्ष्यते। साधिकाराभिषेकः साधकानाम् अभिषेकः इत्यनयोः भेदः स्पष्टं जातं न वा? साधकानाम् अभिषेकः भवति तदनन्तरं तन्त्रसारे अस्माभिः विद्याव्रतम् अधीतम्। विद्याव्रतं भवति। नारायण भवान् ततः तदानीं प्रस्थास्यति। ततः इदानीं देहल्यामेव स्वामिपदः। देहल्यां सम्प्राप्तः 14 तारिकायां तत्र करपात्रस्वामिचरणानां जयन्ती निर्वाणदिवसः भवति। चतुर्दश्यां जी स्वामिपदः तदा धर्मसंघे तो तत्र भवतापि भवान् अपि भागधेयः स्यात्। तदनन्तरं ततः एव वयं हरिद्वारं प्रति प्रस्थास्यामः। हरिद्वारे एकदिवसीयः कार्यक्रमः भवति। पूर्णमास्यां श्वः तद्दिनम् एव रात्रौ प्रतिपदायां वा प्रत्यागमिष्यामः। तत्र ये वागीशस्वरूप ब्रह्मचारिणः सन्ति तत्र राजराजेश्वर्याः स्थानम् अपि वर्तते। तत्र यज्ञादि सौविध्यं भविष्यति। अतः एव सर्वेभ्यः वयं सर्वे तत्रैव भवितव्यम्। दिवाकर महाभागाः तु आगन्तुं न शक्नुवन्ति। सतीशाजी कथयति तेषां मातृवर्याणां कश्चित् समापन समारोहः उद्यापनं वर्तते पूर्णमासी व्रतस्य। और इमे सतीशा महाभागा यदि अवकाशं प्राप्स्यन्ति
जी जी स्वामी तर्हि तेपि ते वायुपत्तनात् साक्षात् हरिद्वारम् एव प्राप्स्यन्ते। जी तो जी के स्वामी कस्यचित् साहाय्येन ते तत्र निर्देशिताः। जी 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 अचो भवतां कुशलं, स्वास्थ्यं समीचीनं वर्तते? हाँ भवतां कृपा स्वामी। अच्छा जी स्वामी प्रणमन्ते स्वामी। अच्छा नारायण। तत्रैव दर्शनं भविष्यति। मोहितः आगच्छति न वा? मोहितः इदानीं अहं न पृष्टवान् स्वामी, अहं पृष्ट्वा वक्ष्यामि अरे स्वामी। कथयति स्म, यदि अवकाशः प्राप्यते तर्हि नूनम् आगमिष्यामि। जी हाँ अवकाशस्य समस्या अस्ति स्वामी। यदि आगच्छति तर्हि शोभनं। स च दीक्षितः, दीक्षितेषु एव जी भवति। स्वामी। जी अच्छा, स्वामी। भवतां स्वास्थ्यं समीचीनं वर्तते? अनुकूलं स्वामी। शोभनम्। अच्छा जी, भगवान् पठ्यताम्, अभिषेकविधानं पठ्यताम्। अभिषिञ्चन्ति भुक्तिमुक्तये महतो यत् स्वपरिश्रुतैः परामृतनिर्झरैरिदं शिवयोर्नेत्रमुपास्महे परम्। अथ शास्त्रान्तराभिहितै तच्छास्त्रसूचितबीजदीक्षादीक्षितान् श्रुतिशील समाचार आचार्यान् साधकान् चाभिषेचयितुं श्रीभगवान् उवाच। अभिषेकं प्रवक्ष्यामि यथा यस्येह दीयते। यथेति जयेति कर्तव्यता यस्येति आचार्यस्य साधकस्य वा दीयते तथा तस्याभिषेकं प्रवक्ष्यामि इति प्रतिज्ञा। तत्र अष्टभिः कलशैर्देय आचार्यस्य विधानतः। आचार्यस्य अभिषेकः अष्टकलशैर्भवति। अष्टकलशैः अष्टौ तो प्रागादिदिक्षु अष्टौ कलशाः सन्, यथा श्रीचक्रस्य प्रतिष्ठापनं भवति तत्रापि अष्टकलशे अभिमन्त्रितेन जलेन श्रीचक्रस्य अभिषेकः भवति। तद्वत् आचार्याभिषेकः अपि तदैव भवति। विधानमीशानदिशि स्वस्तिकादिमण्डलगत श्रीपर्णाद्यासनोपविष्टस्य विहितन्यासस्य अमृतेशयार्चितस्य काञ्चिकौदोन्मृद्गोमय दूर्वा सिद्धार्थादिपूर्णदीपकलश निर्भत्सनतः शमितविघ्नस्य परमन्त्रस्फारावेश निष्यन्ति परामृतधारासार चिन्तनेन सह शिरसि कलशाम्बः क्षेपात्मकम्। ये च ते कलशाः। शिरसि कलशाम्बः क्षेपात्मकम् अभिषेकः भवति। तत् कस्य भवति? एका श्लोकसङ्ख्या किं भवति? श्लोकसङ्ख्या द्वितीय पञ्चमेधिकारे पञ्चमाधिकारे ते च पञ्चमे अधिकारे प्रारम्भः श्रूयतां सम्प्रवक्ष्यामि। ते च विद्येश्वरा प्रोक्ताः समुद्राश्च सगर्भगाः। ते अष्टकलशात्मकः। ते अष्टकलश समुद्राष्टकाम्भोवृतः श्रीमदमृतेश भैरवस्पाराविष्ट अनन्तादि विद्येश्वराधिष्ठिता भाव्या इत्यर्थः। सगर्भगा इति रत्नौष यक्षदा क्व पठ्यते भवता कुत्र पठ्यते? ते च विद्येश्वरः स कस्मिन् पञ्चमे अधिकारे षष्ठे वा? पंचमाधिकारः। पंचमोधिकारः द्वितीयश्लोकः। समुद्राः अष्टकाम्भोवृताः अष्टसमुद्र जलेन संभृताः ये कलशाः सन्ति ते विद्येश्वराः इति प्रोक्ताः। समुद्राश्च सगर्भगाः गर्भगाः गर्भे ये रत्नौषधि अक्षतादियुक्ताः ते एतस्मिन् पञ्चरत्नम् औषधि इत्यादीनाम् अक्षतादीनि प्रक्षिप्यन्ते। कलशाः किं भवन्ति? कलशाः भवन्ति विद्येश्वराः। कलशविषयं पक्षान्तरम् आह। पञ्चभिर्भूतसङ्ख्यातैः संख्यैर्वा त्रिभिर्वा तत्त्वरूपकैः
आत्मविद्या शिवाख्यैस्तु एकेनापि शिवात्मना। यदि पुरापि एकवारम् आगतः तत्र कलशादिविषयं पक्षान्तरे एकस्तु अष्टकलशपक्षः, अष्टौ कलशाः स्थाप्यन्ते। द्वितीयपक्षे पञ्चविरभूतसङ्ख्ये वा पञ्चभूतसङ्ख्या पृथिव्यप्तेजवायुः आकाश इत्यसङ्ख्याकाः यद्वा पञ्चकलात्मकाः त्रिभिर्वा आत्मविद्या शिवतत्त्वरूप तत्त्वरूपैर्वा कलशैः कलशत्रयेण आत्मविद्या शिवाख्यैष। आत्मविद्या शिवा इत्यत्रापि निवृत्त्यादिकला आत्मविद्या आत्मतत्त्वं विद्यातत्त्वं शिवतत्त्वं त्रिभिः अत्र पक्षद्वयमेव सुसङ्गतम्। शोधनादिपक्षे आत्मतत्त्वं भवति पृथिव्यादि पुरुषान्तं, पुरुषान्तं विद्यातत्त्वं भवति नियत्यादि मायान्तं, शिवतत्त्वं भवति शुद्ध विद्यादि शिवान्तं। और ये आज तत्र भूतशुद्धि विषये अन्यत्र मतान्तरे अत्र त्रिविधं मतं वर्तते। त्रिविधं त्रिविधम् एकम् आत्मतत्त्वं शोधय, विद्यातत्त्वं शोधय, शिवतत्त्वम्। इयं वर्तते मायान्ततत्त्वे सदहं शिवं, यत्र सत् चित् आनन्द इति अत्र सम्पर्कः अपेक्षते। तत्र सदादिविशिष्टः भवति मायान्ततत्त्वं, तद्भवति आत्मतत्त्वम् इति केषाञ्चित् मते सदैव आत्मतत्त्वम्। आत्मतत्त्वं मायान्ततत्त्वे सदहं शिवोऽहं, शक्त्यन्ततत्त्वे चिदहं शिवोऽहं। शुद्धविद्याम् आरभ्य शक्तिपर्यन्तं विद्यात्मकं, तत्तु चैतन्यात्मकं चिदात्मकं। शक्त्यन्ततत्त्वे चिदहं शिवोऽहं, तत्तु चैतन्यात्मकं विद्यातत्त्वं मन्यते। शिवान्ततत्त्वे सुखदः शिवोऽहं, शिवः एकलः तत्त्वः। शिवतत्त्वं बोधयामि, शिवान्ततत्त्वे सुखदः शिवोऽहं, ततः परं पूर्णमनुत्तरं, ततः शिवतत्त्वात् परतरे अनाश्रिताः अनुत्तरः इत्यादि भवति। तु येन गुरुक्रमात् यादृशम् आचमनादिकम् अधिगतं तादृशेनैव करणीयम्। यतोहि एतेषां मायान्त शक्त्यन्त शिवान्त इति तत्त्वे शोधनं सम्यक् अस्य संगतिर्न भवति। शोधनस्य स्थूलसूक्ष्मकारणशरीराणां मायिक आणव मायिक कार्मणमलानां शोधनं सम्यक् न सिद्ध्यति। अधिकारार्थमाचार्यो साधके सिद्धिकामतः अभिषिक्तो यनुज्ञाता प्रकुर्यात् मंत्रसाधनम्। आचार्याणां विषयः किमर्थं क्रियते? अधिकारार्थम् अन्यान् अधिकारयितुम् और मंत्रादौ ऋषूणां दीक्षादि अधिकार प्राप्त्यर्थं भवति। अधिकारार्थम् आचार्यः साधकैः सिद्धिकामतः, ये साधकाः ये सद्यः मंत्रदीक्षा जाता तेषां सिद्धिकामतः यत् तन्त्रसारे विद्याव्रतं यदस्माभिः अधीतं, विद्याव्रतस्य तत्र पुरश्चर्या नाम पुरः मंत्रदीक्षायाः अनन्तरं यत् आचरणं यत् आचर्यते तस्य पुरश्चरणम् इति नाम। यत् पुरश्चरणं साधकानां भवति। अभिषिक्तो यनुज्ञातः प्रकुर्यान् मंत्रसाधनं न तु उदासीत। यदि मंत्रदीक्षां लब्ध्वा यदि पुरश्चरणं न करोति तो आगमान्तरे आगमेषु एवं प्रोक्तं यस्य तु प्रेतः जायते, प्रेतः भवति। अतएव मंत्रदीक्षाया अनन्तरं सः अवश्यमेव तस्य पुरश्चरणादिकं करणीयम्। तेन अयं तद्व्रतस्तत्समाचारस्तद्भक्तस्तत्परायणाः परिपवित्राहार निरतो लघुभाषी संयतेन्द्रियाः ये कान्ते पुरश्चर्यार्थं किं कुर्यात्? तद्व्रतः। ये मृत्युंजय इत्यादि व्रतानां यत् तत् इष्टदेवतानुरोधेन यद्व्रतं भवति तद्व्रतः, तत्समाचारः, तस्य ये कुलाचाराः भवन्ति, यापि कुलाचाराः ईदृशाः एव भवन्ति,
तद्भृतस्तत्समाचार तद्भक्तः तत्परायणाः पवित्राहारनिरतो पवित्राहारः पयसक्तु फल पयः सक्तु फल इत्यादि हविष्यान्नं भुक्त्वा स्थण्डिलेशयः इत्यादि नियमवत् पुरुषचर्याङ्ग नियमवत् विद्याव्रतोचितं यत् लघुवाशी संयते इन्द्रियः मातङ्गक्रमे मातङ्गेश्वरी क्रमे यद् वर्तते मध्यपलाशपत्र पत्रालिवर्ज्य मध्यपत्र मध्यपत्रवर्ज्य पलाश पत्रालि परिमितम् एकवार भोजनम् तद् भोजनेऽपि शूद्र अनवहत धान्यं सेव्यते शूद्रेण अवहितेन धान्येन यदि पुरस्चरणं क्रियते मन्त्रसिद्धिर्न भविष्यति। तद् मौनं मन्त्रार्थचिन्तनं वाराणस्यां कुट्टी चावल किं किं भवति कुट्टी चावल यूज्ड अच्छा कुट्टी चावल एकादशी द्वादश्यां वा एकादश्यां तत् किं भवति मौनं मन्त्रार्थचिन्तनम् इन्द्रियनिग्रह अप्रतिग्रह पुरश्चर्या विद्याव्रते पुरश्चरणकाले परिग्रह न क्रियते परिग्रहार्थं केचन इदानीं पुरश्चरणं कुर्वन्ति तच्च मोघं याति इन्द्रियनिग्रह गुरुप्रणतिः गुरुतत्तुल्यानां पुरतः अपि गुरुप्रणतिः सुरविगन्धानुलेपनं सुवसनं सर्वादौ भवति सुगन्धामलकस्नानं सुरविगन्धानुलेपनं सुप्रक्षालित सुरविगन्धानुलेपनं सुवसनं सुरविगन्धानुलेपनं सुप्रक्षालित दर्भास्तीर्णासन शयनं सुप्रक्षालित दर्भास्तीर्ण आसन शयनं तत्सर्वं त्रिशमनं पलाश मध्य पत्रालिवर्ज्य पलाश पत्र मितैकवार भोजनं त्रिशमनम् अशक्तौ तु प्रातः स्नानमात्रम् इत्यादिभिः पुरुषचर्याङ्ग तद्भवति पवित्राहारनिरतो लघुवाशी यत् पलाशपत्राल्यं यावत् परिमितं यावत् भोजनम् आयाति तावदेव भोक्तव्यं संयतेन्द्रियः एकान्ते तत्र एकान्तः यत्र वृत्तीनां विकल्पानाम् अभावः भवति तत् एकान्तम् इति तन्त्रशास्त्रे लिखितम् अस्य पूर्वं किं लिखितम् अस्माभिः किम् अधीतम् एकान्ते ये कस्मिंश्चित् तन्त्रे आसीत् अस्य पूर्वम् अस्माभिः किम् अधीतं चिदगञ्चन्द्रिकायां यद्वा ये अस्मिन् महार्थमञ्जर्याम् एकान्ते अपरः लौकिकम् एकान्तस्तु एकान विजने अच्छदि दृष्टे गहने वने यत्र ग्रामस्य छत्र इत्यस्य दर्शनं न भवति तावत् गहने वने प्रविश्य तत्र अभ्यासः क्रियते विद्याभ्यासः यद्वा पुरश्चरणादिकं क्रियते विजनं यत्र तन्त्रेषु हस्तविस्तरः वर्तते पुण्यक्षेत्रे तु पुण्यसरित्शैल निम्नापगा महानद्याः तीरे पर्वतशिखरे पुण्यवृक्षसन्निधौ देवायतने तीर्थायतनगोचरे सर्वसङ्गोज्झितमनः साधको जपमाम् आसरे सर्वसङ्गोज्झितमनः सर्वेभ्यः तत् सङ्गरहितः भूत्वा साधकः जपं कुर्यात् एतावता साधकस्य मन्त्रसिद्ध्यर्थं यत् अस्य अस्माकं क्रमे प्रथमाभिषेकः भवति द्वितीयाभिषेकः भवति गुरुतः शास्त्रतश्च अधिगता शेषरहस्य परमार्थानां गुरुः पूर्णाभिषेकाख्यं द्वितीयम् अभिषेकं कुर्यात् द्वितीयं भवति कस्य अधिकारार्थम् आचार्याणां लक्ष्यमेकं जपेत् मन्त्री पूर्वसेवा समन्वितं तेन सामान्य कर्माणि सिद्ध्यन्ते साधकस्य तु एकलक्ष्येन ये अस्माभिः अधीतम् एव अधीतमस्ति एकलक्ष्येन लौकिकी सिद्धिं प्राप्नोति दशलक्षेण भौमीं सिद्धिम् आन्तरिक्षीं सिद्धिं लभते
50 लक्षेण दिव्यां सिद्धिमाप्नोति 1 कोटि जप्ते 1 कोटि कृते जप्य ऐश्वरीं सिद्धिमाप्नुयात्। ईश्वर संबंधी ईश्वरस्य भावं प्राप्नोति। व्यापकस्तु शिवो भूत्वा निग्रहानुग्रह क्षमा था 1 कोटि मृत्युजित मंत्रस्य जपेन निग्रहानुग्रह क्षमा शिव एव भवति। यथैच्छं कुरुते सर्वं धारयेत् संहरेत् वृषम् सर्वगः सर्वकर्ता च सर्वज्ञो भवति ध्रुवम् इति यः अस्माभिः पठितम् आसीत्। नेत्रोद्योते अभिषेकविधिर्नाम पंचमोऽधिकारः। पूर्वपटलादिगतार्थानुवादेन अन्यत् अवतारयितुं दिव्योवाच। पूर्वपटले यः अर्थः तस्य सम्बन्धी यत् अग्रे भवति तत् अन्यत् अवतारयितुं यद्वा पाठभेदे पूर्वपटलादिगत अर्थानुवादात् अन्यत् किञ्चित् भिन्नम् अवतारयितुं श्रीदेवी उवाच। श्रुतो मया महादेव सिद्धिमोक्षदः अधुना श्रोतुमिच्छामि सिद्धित्रयसमन्वितम् अमृतेशं महात्मानं सर्वप्राणिजीवितं यथा सिद्धिप्रदं लोके मानवानां निरन्तरं पूर्वोक्तदुष्टशमनम् अपमृत्युविनाशनम् आप्यायनं शरीरस्य शान्तिपुष्टिप्रदं शुभम् श्रूयतां संप्रवक्ष्यामि रहस्यं परमाधिकारोक्त वाच्यवाचकात्मा मंत्ररूपो मृत्युजित्। वाच्यवाचकात्मरूप प्रथम द्वितीय अधिकारे वाच्यवाचकात् वाचकः प्रणवपूर्वकं जकार दीर्घ उकारः सानुस्वारः और सकारः सविसर्गः सकारात्मकः मंत्रः तस्य वाचकः मृत्युजित् भट्टारकः इति यत् प्रोक्तम् आसीत्। तृतीय चतुर्थाधिकारो नित्यनैमित्तिककर्मणां मोक्षदः नित्यनैमित्तिककर्मणां मोक्षदः परंपराया मोक्षप्रदत्वम्। पंचमाधिकारो उक्त काम्यकर्मतः सामान्येन सिद्धिप्रदश्च मया श्रुतः। भगवती कथयति परमेश्वरम्। इदानीं तु तमेव भौमदिव्यान्तरिक्ष सिद्धिप्रदम् अमृतेशं विश्वजीवनं महान्तमात्मानं याया सिद्धिर्यया यथा सिद्धे तत्प्रदं लोके सर्वत्र भूतसर्गे द्वितीयाधिकारोक्तदृशा विशेषतो व्याधि आदिबाधितानां मनुष्याणां तत्र द्विविधा वर्तते। त्रिविध ताप आदि व्याधिग्रस्तानां और अन्यत् यत् भवरोगग्रस्तानां अविद्यादिभिः व्यामोहितानां मनुष्याणां हितंकरं श्रोतुमिच्छामि। हितंकरत्वं पूर्व उक्त इत्यादिना स्फुटीकृतम्। शान्तिः ग्रहादिदोषनिवृत्तिः आप्यायः शुष्कस्य सरसीभावः पुष्टिः पूर्णाङ्गता। पुष्टिः पोषे इति इत्यस्मात् पुष्टिः पूर्णाङ्गता। शुभं दारुगत्यादि परम्। एवं पृष्टः श्री भगवान् श्रूयतां संप्रवक्ष्यामि रहस्यं परमाद्भुतं यथा तरन्ति मनुजा दुःखो दधिपरिप्लुताः अपमृत्युशताक्रान्ता जना दारिद्र्यसंयुताः आधिव्याधिभयोद्विग्नाः पापौघैर्विनिपीडिताः मुच्यन्ते यथा सर्वे पूर्वोक्ते दारुणे प्रिये त्रिविधं तदुपायन्तु स्थूलं सूक्ष्मं परं च तत्। ये पूर्वोक्त दुष्टम यद प्रोक्तम तस्य शमनम तद्दुष्टम किम अग्रे एकवारं पुनरावृत्ति क्रियते। स्थूणानि खनन न्यायेन अपमृत्युशताक्रांत दुःखोदरि परिप्लुताः दारिद्र्य आधिव्याधि भयेन उद्विग्नाः पापौघैर्विनिपीडिताः। पापौघै नाम पाप्मनां परिपाकेन विनिपीडिताः यथा ते सर्वे प्रमुच्यन्ते तत् स्थूलं सूक्ष्मं त्रिविधम् उपायं वदामि। मनुजा इति कृपास्पदता अतिशयस्त्वेन चोदिता यथा तरन्ति न दुःखादिभाजो भवन्ति दारुणैर्भूतादिभिश्च यथा मुच्यन्ते त्यज्यन्ते तथा प्रोक्तवीर्यसार मृत्युजित परमार्थ रहस्यं तत्रोपाय रूपं वस्तु यत्तत् संप्रवक्ष्यामि। अच्छा, तो पूर्व सूक्ष्म कारण उपायाः के सन्ति? स्थूलं यजनं होमः जपो समुद्रकं मुद्रया यंत्राणि मोहनादीनि मंत्रराट कुरुते वृषम्।
तत्र पुरा मारण मोहन इत्यादि मंत्राणां मारणं तु नास्ति, किन्तु मोहन पुष्टिकर मंत्राणां उल्लेखः जातः। चतुरस्रं तस्योपरि त्रिकोणं षट्कोणं द्वादशाकम् इति तस्य मध्ये साध्य अक्षरं बद्ध्वा और यत् अनुलोम विलोमेन पुटितं तत् मंत्रं बद्ध्वा तस्य अर्चना वा क्रियते। तत् पुरास्य प्रसंगः आगतः यंत्रलेखनस्य। मंत्रराट इत्यादि ये भवति स्थूलं यजनम होमः जपः ध्यानं मुद्रादिदर्शनं यंत्राणि यंत्राणाम् अर्चनं मोहनादीनि यत् मंत्रेण साध्यन्ते तत् स्थूलं भवति। सूक्ष्मं चक्रादि योगेन कलानाड्युदयेन च परं सर्वात्मकं चैव मोक्षदं मृत्युजित् भवेत्। सूक्ष्मं भवति चक्रादि योगेन नाडी चक्रादि योगेन कला अवयव मुहूर्त इत्यादि युगलक्षण कालः तत्प्रधानो यो नाड्युदयः। अत्र नाडी उदयः इत्यस्य एकस्तु आदि मध्य अन्त नाडीनाम् उदयः इत्यप्यर्थः भवति लौकिके ज्योतिषशास्त्रे। पारमार्थिके ज्योतिषशास्त्रे इडानाली पिंगला नाडी इत्यनयोः उदयः अस्तं च येषु प्राणस्य अस्तं उदयश्च अभिप्रेतम्। सप्तमाधिकार भावित षट्चक्र षोडशाधारादो यो योगः चक्रादि षोडश चक्रेषु आधारेषु कलानाडी आदीनाम् उदयेन कला अवयव मुहूर्तादि उपलक्षणपरा तत्प्रधानो यो नाडी उदयः तेन श्री स्वच्छंदादि युक्त बाह्यांतर रौद्र इतरादि कालैकी कारेण प्रयुक्तो मंत्रराट स्वच्छंद शास्त्रे बाह्यांतर अभ्यंतरे यत अभ्यंतरे नाडीनामुदयः बाह्ये नाडीनामुदयः कालस्य प्रवर्तनं यद्भवति तत्र रौद्रे अंतर रौद्रेतरादि कालेकीकरणेन प्रयुक्तो महान् मंत्रराट स्ववीर्य स्फारणे रौद्रेतर इतरादि नाडीनामुदयः रौद्र इतरादि कौलिकीकारेण रुद्र इतरः अर्थात रौद्र इतरादि काल एकीकारेण प्रयुक्तो मंत्रराट। ये ब्रह्मस्य भवति तदनन्तरं भवति कस्य विष्णोः तदनन्तरं रुद्रस्य तदनन्तरम् अक्षरस्य कालं भवति कालः तत् त्रिश्रीणां कालस्य एकीकारेण यत् मंत्रराटः प्रवर्तते स्ववीर्यस्फारेण मंत्रवीर्यस्य स्फारेण विस्तारेण तत् सूक्ष्मम् उपायं भवति। तेन व्याधीनां नाशनं भवति। प्रथमेन तु ऐहिकी दुष्टग्रहादीनां प्रशमनं भवति। स्पष्टम्? स्पष्टम्। अत्र हिंदी टीका वर्तते अस्मिन् स्वामीजी। अच्छा, हिंदी टीकायां किं लिखितम्? अत्र अधिकार में बतलाया जाने वाला षट्चक्र 16 आधार आदि विषयों वाला जो योग उससे अस्य पठ्यताम् अष्टमः सप्तमाधिकार योगेन। अच्छा, ठीक सप्तमाधिकारे यत् प्रोक्तं षट्चक्र षोडशाधार युक्तं यः योगः पठ्यतां भवता साधु पठ्यते। जाने वाला षट्चक्र 16 आधार आदि विषयों वाला जो योग उससे तथा कला काल के अवयव मुहूर्त आदि उसका सहायक जो नाड़ी का उदय उस स्वच्छंद तंत्र आदि ग्रंथों में उक्त बाह्य आभ्यंतर रौद्र शांत आदि काल को एक करने से प्रयुक्त मंत्रराट स्ववीर्य स्फारण के द्वारा सूक्ष्म उपाय वाले व्याधि आदि का नाश करता है। नहीं, सूक्ष्म उपायम उक्तलक्षणं सूक्ष्म उपायं सूक्ष्म उपायं षट्चक्र षोडशाधार इत्यादि रूपेण यः रौद्र इतरादि कालस्य एकीकारेण प्रयुक्तः तस्य सूक्ष्म उपायम् इति नाम। तेन किं भवति? व्याधिनाशनं परं सर्वात्मकं चैव मोक्षदं मृत्युजित् भवेत्। तो परमः स्थूलेन प्रतिबन्धानां नाशः भवति।
दुष्टानां नाशः भवति, सूक्ष्मेण व्याधिनाशनं भवति सूक्ष्म उपायेन, और पर उपायेन भवति मोक्षः। परम सर्वात्मकं चैव सर्वात्मभावं प्राप्य मुक्तः मृत्युजित् भवेत्। मृत्युजित् नाम जन्म मृत्यु परम्पराम् अतिवर्तते, अत्येति। यदा ये किं मृतो हि को यस्य पुनर्न मृत्यु, मृत्युः सैव भवति यस्य पुनः मृत्युर्न भविष्यति। यदा मृत्युवशाघ्रातः कालेन कलितप्रिये दृष्टस्तत्प्रतिघातार्थम् अमृतेशं यजेत् तदा सर्वश्वेतोपचारेण पूर्वोक्त विधिना ततः। इदानीं मृत्यु अपमृत्युः महामृत्यु इत्यादि यदा मृत्युवशाघ्रातः कालेन कलितः प्रिये, मृत्युवशात् यथा ये कालः भवति तस्य किं कश्चित् कालः सर्वेषां भवति, तत् यथा जन्मकालः भवति तद्वत् सर्वेषां प्राणिनां मृत्युकालः अपि भवति। जातस्य हि ध्रुव मृत्युः। हाँ, जन्मकाले तस्य मंत्राः सन्ति। रात्रिसूक्तस्य रात्रिं प्रबुध्ये जननी मयो भू इत्यादिवत् यद्वा नारायणाष्टाक्षरमन्त्रस्य जपेन कश्चित् स्वरोदयेऽपि कश्चित् उपायः वर्तते, तेन मम मृत्युः आसन्नः इति पूर्वमेव ज्ञातुं शक्यते। NDE इति आङ्ग्लभाषिणः अस्य कथयन्ति। अस्य अर्थः तु तदानीं यदा मृत्युवशा आघ्रात कालेन कलितः प्रिये दृष्टस् तत्प्रतिघातार्थम् अमृतेशं यजे, तदानीम् अमृतेशस्य मृत्युजित् भट्टारकस्य अर्चनम् आरभेत् सर्वश्वेतोपचारेण। गन्धाक्षत पुष्प धूप दीप नैवेद्यादीनि सर्वाणि श्वेतवर्णानि सन्ति। धवलः। मृत्यु अपमृत्युः कालो महामृत्युः विधानं तृतीयाधिकारोक्तम्। अपमृत्युः कालः महामृत्युः। अमृतेशं यजेत् तदा अमृतेश भट्टारकं मृत्युजित् भट्टारकं तदानीं यजेत, स्वयं यजेत, अन्येभ्यः वा यजनं कारयेत्। इत्यपि अस्माभिः पठितम् आसीत्। यस्य नाम समुद्दिश्य पूजयेन् मृत्युजित् विभुं मृत्युर्तरते शीघ्रं सत्यं वैनारतं वचः। स्पष्टं। क्षितशर्करया युते घृतक्षीरप्लुतैस्तिले पुण्यदारु इन्धने वह्नौ कुण्डे व्रते त्रिवैघले पुरास्य कुण्डस्य विधानं विस्तरेण प्रोक्तं महारक्षाविधानं रक्षोघन इत्यादिभिः जुहुयाद्यस्य नामतः यस्य अमुकस्य अमुक नामगोत्रस्य तत् उल्लेखं कृत्वा महाशान्तिर्भवेत् क्षिप्रं गतस्यापि यमक्षयम्। यदि आसन्न मृत्योः अपि किं भवति, महाशान्तिर्भवति इति पठितम् आसीत्। सुगन्धिघृतयोगे अच्छा तद्दिनं भवान् न आगतः, तदानीं सुगन्धिघृतयोगेन क्षीरभिक्षमये नले तत्स्वयं भवता पठितव्यं। वयम् अग्रे सरामः। तिलतण्डुलम् आक्षीकम् आज्यक्षीर इत्यादिभिः गुग्गुलो तत्तत् कामनाभेदेन तत्तत् द्रव्यैः होमादिकं विधाय यथोक्तं फलं प्राप्यते। यं मंत्रं जपेद् विद्यान् अमृतेशेन सम्पुटं तस्य सिद्ध्यति सक्षिप्रं भाग्यहीनो वियो भवेत्। ये मंत्रं यथा त्र्यंबकः गायत्री जातवेदसे यद्वा अन्यानि सन्ति, तामग्निवर्णा दुर्गा सूक्तं जातवेदस्तत् सर्वम् अनेन ओम जुम सह मंत्रं पठित्वा सा जुमो ओम जुम सह यद्वा तत्पठेत ओम जुम सह नमोऽग्निर्गेभ्यो देवानां हृदयेभ्यो नमो विजिनवद्गेभ्यो नमो वीक्षिणद्गेभ्यो नमः हानिरहतेभ्यः जुम सह ओम सह जुम ओम सहजुमो येन केनापि यं मंत्रं जपेत् विद्वान् अमृतेशेन सम्पुटं। किन्तु अत्र अविदुषां प्रसङ्गः नास्ति। गायत्री मंत्र व्याहृतिः त्र्यंबक गायत्री श्रूयतां त्र्यंबकं व्यामहे तत्सवितुर्वरेण्यं
नहीं, सुगंधिं पुष्टिवर्धनम् त्र्यंबकं जावे हाँ। भर्गो देवस्य धीमहि खराति यतो न दहाति वेद सुगंधिं पुष्टिवर्धनम् अपि एवं त्रिभिः सम्पुटिता अपि किन्तु तत्र वर्तते। अमृतेशेन सम्पुटम् अमृतेशः अत्र अमृतेश इति पदेन यत् पुरा अस्मिन् नेत्रतन्त्रे यस्य मन्त्रस्य उद्धारः तस्य प्रसङ्गः वर्तते। तो यद्यपि भाग्यहीनः तस्यापि सद्यः सिद्धिर्भवति। क्षीणगात्रस्य देवेशी भेषजं मन्त्रसम्पुटं दीयते तत्क्षणात् देवी स पुष्टिं बलते बलि। तो क्षीणस्य क्षीणगात्रस्य अपि अस्य मन्त्रेण सम्पुटितेन सः पुष्टः जायते, तस्य धातूनां दौर्बल्यं पुष्यति अपगच्छति। हृत्पद्ममध्यगं जीवं चन्द्रमण्डलमध्यगं साध्यर्णरोधितं कृत्वा मृत्योरुत्तरते भृशं सविसर्गः सकार होम बीज प्रणवैः। सविसर्गः सकारः सः होमः सकार होम बीजः जों प्रणवैः ओंकारः। एभ्यः निकटात् क्रमात् क्रमं बहिर्निसृते रोधितम् अष्टासु दिक्षु ध्यातैराक्रान्तं चन्द्रबिम्बसन्निविष्टम् आत्मानं परस्य वा जीवं यः करोति ध्यायति समृत्युं तरति। कृत्वाति अंतर्भावित णिजर्थोपि कृत्वा अंतः कृत्वा अंतर्भावयित्वा साध्यर्णरोधितं कृत्वा ध्यायेत् देहं तु योगवित् सर्वव्याधि विनिर्मुक्ता स भवेत् नात्र संशयः। यत्र केवलं श्रीमद्भागवते उक्तं योगे नैव दहेत् अम्भः। योगिनां कृते औषधादि सेवनं निषिद्धं वर्तते। योगे नैव दहेदम्भः। तो योगः कीदृशः एवं मृत्युंजय अमृतस्य आत्मनः अमृतत्वस्य भावनया किं भवति अम्भः अर्थात् ये पाप्मना रोग इत्यादीनां नाशः भवति। रोगे क्षीरो तत्र सर्वव्याधि विनिर्मुक्ताः जीवदेहस्य अयं रोधनप्रयोगः। क्षीरोद पद्ममध्यस्थम् अमृतोर्मि विराकुलं क्षीरसमुद्रं ध्यायतां। क्षीरसमुद्रे एकः पद्म वर्तते कमलं कमलपुष्पं तस्य मध्ये कर्णिकायाम् अमृतोर्भिराकुलं तस्य कर्णिकायां ये तत् दोलायमानम् अमृतस्य क्षीरम् अमृताम्बोधिः एव तावत् तस्य मध्ये शीतसरोवरः। तत्र केवलं पद्म एव लिखितं किन्तु क्षीराब्धि मध्यस्थ शीतसरोवरः इति नेत्रोद्योतकारः श्वेतकमलस्य कर्णिका मध्ये अमृतस्य इन्दूपविष्टं तस्य मध्ये चन्द्रमण्डलं ध्यात्वा ऊर्ध्वाधः शशिरुद्धं तु साध्यरणैः सम्पुटीकृतं सकाराद्यरणे सः आदौ सहजूं सः ओम इति मंत्रं पठित्वा विलोमेन तस्य सम्पुटीकृतं ध्यायते सुप्रहृष्टात्मा आत्मनोऽपि परस्य वा स्वार्थमपि ध्यायेत् आत्मनः कृते ध्यायेत् अन्येषां कृते वा ध्यायेत् स बाह्याभ्यन्तरं शुभ्रं सुधापूरितविग्रहम् अनुद्विग्नमनायासं सर्वरोगैः प्रमुच्यते। स अभ्यन्तरे बाह्ये यथा विष्णोः किं सबाह्याभ्यन्तरशुचिः तद्वत् मृत्युंजय भट्टारकस्य ध्यानेन अपि बाह्ये शुभ्रः अभ्यन्तरे शुभ्रः अमृतेन संभृतं विग्रहवान् भूत्वा अनुद्विग्नमनः अनायासं सर्वरोगैः प्रमुच्यते। रोगिणः भवन्ति उद्विग्नमनसा मम रोगः कदानीं नङ्क्ष्यति कदानीं च नस्य उपचारः भविष्यति न वा इति रोगिणः प्रायशः उद्विग्नमनसाः सन्ति। रोचना कुङ्कुमेनैव क्षीरेणैव समन्वितः सितपद्मेष्टपत्रे तु मध्ये साध्यर्णरोधितः। तो यत्
क्षीरसागरे तत्तु यावत् सामान्यं तस्य मध्ये अष्टपत्रकमलं दलम् अष्टदलकमलं वर्तते। सकारादिवर्णेन सकाराद्यर्णैः तत्र सकारादि केषाञ्चित् मते सकाराद्यर्णैः सानुस्वारः सकारः आदिः यस्य सकारः तेन रोधितः सादि अर्णरोधितः सर्वव्याधिसमाक्रान्तं चन्द्रमण्डलेन वेष्टितः चतुष्कोण वपुराक्रांतो चतुष्कोण विपुरा मृत्युंजय यन्त्रस्य लेखनावसरे यत् यन्त्रम् उद्दिष्टमासीत् तदेव इहापि पुनरावृत्तम्। चतुष्कोणपुराक्रांतो वज्रभूवज्रलाञ्छितः मुच्यते नात्र संदेहः सर्वव्याधिनिपीडनात्। सर्वव्याधीन् ये तो व्याधयः भवन्ति ते क्लेशाः व्याधिस्त्यान निद्रालस्य प्रमाद अविरति भ्रांत दर्शन अलब्ध भूमिकत्व इत्यादीनां योगस्य समाधौ विघ्नानि सन्ति। ते प्रत्यवाया विघ्ना अंतराय ये अंतरे साधक सिद्धित्यनयोरन्तरा गच्छन्ति ते अंतराय तेऽन्तरायाः तेषामपि योगेनैव तेषां प्रशमनं भवति। अतएव अत्र मुच्यते नात्र संदेहः सर्वव्याधिनिपीडनात्। सर्वेषामेव व्याधीनां तत्तेन निपीडनं भवति मोक्षः भवति। वज्रभूत वज्र इत्यादि समधितिष्ठितानि वज्राणि ध्यायेत् इति शिक्षयते। षोडशारे महाचक्रे षोडशस्वरभूति ये पुरा एकवारम् अस्य यन्त्रस्य लेखः आगतः। तस्य वज्रलाञ्छितः चतुष्कोणस्य अग्रे तस्य परितः षोडशारः भवति। तस्मिन् षोडशस्वर अकारादि अहकारान्त विसर्गान्तानाम् आद्यन्त मंत्रयोगेन मध्ये नाम समालिखेत्। तो आद्यन्त अनेन षोडशस्वरेभ्यः भूषितः तन्मध्ये नाम ये साध्यस्य नाम रुग्णस्य नाम लिखेत्। जीवान्तः शान्तमध्यस्थं वर्णान्तेन अभिरक्षितम्। जीवान्तः तत् नाम लिखित्वा तदनन्तरं शान्तमध्यस्थं वर्णान्तेन अभिरक्षितम्। तस्य किं हिन्द्यां किमस्ति? मंत्र संपुटितम साध्य नाम लिखिए। साध्यस्य नाम लिखित्वा उसके भीतर जीवन्तः शान्तमध्यस्थ वर्णान्तेनाविरक्षितं प्रत्यर्णम् अमृतेशेन संपुटित्वा तु सर्वतः ये त्र्यक्षरेण मंत्रेण संपुटीकृत्वा मध्ये दलेषु सर्वेषु शशिमण्डलमध्यगं बाह्ये तु द्विगुणं पद्मम् कादिशान्तक्रमेण तु द्विगुणितं भविष्यति। द्वात्रिंशत् ककारादि शान्तक्रमेण क च वर्गः ट वर्गः त वर्गः प वर्गः विंशति प यरलवाः पंच श कति जाता? द्वात्रिंशत् आदिशान्तक्रमेण तु पूर्ववत्तु लिखेत् मंत्री प्रतिसाद्यर्ण रोदितं। प्रति मंत्रं सकारः आदि येषां तेन वर्णेन रोदितं संपुटितं तत् लिखेत्। वर्णं तदन्तः साध्यस्य नाम बाह्येर्कमण्डलं तदनन्तरं साध्यस्य नाम लिखित्वा तदनन्तरं बाह्ये तस्य बहिः अर्कमण्डलम् अर्थात् द्वादशमण्डलं लिखेत्। ये अत्र सम्यक् मुद्रितं। द्वात्रिंशत्तमः श्लोकः पठ्यते भवतः। द्वात्रिंशत्तमे श्लोके। हाँ स्वामी जी। द्वात्रिंशत्तमः श्लोकः अस्य हिन्द्याम् अनुवादः किमस्ति?
षोडश दल प्रत्येक वर्ण को अमृतेश से सर्वतः संपुटित कर सभी दलों के मध्य में चंद्रमंडल मध्यवर्ती को मंत्र वेदता लिखे। षोडश कमल के बाहर 2 गुना दलों को लिखे जिसमें क से लेकर ह तक वर्ण हो। प्रत्येक वर्ण साध्यर्ण से रोधित होना चाहिए। उसके भीतर साध्य का नाम और बाहर सूर्य मंडल बना दे। नीचे चारों ओर पुरंदरपुर के द्वारा घेर दे। सफेद चंदन गोरोचन दूध मिलाकर उससे मंत्रराज को लिखकर उस पर कर्पूर का चूर्ण छिड़क दे। यह महारक्षा विधान पुष्टि और सौभाग्यदायक है। हे महादेवी, इस चक्र की श्वेत पुष्प आदि से पूजा कर मधु के बीच में रख दे। इसी प्रकार 1 सप्ताह का करने से साधक मृत्युंजयी हो जाता है। सप्ताहं मधुमध्ये निहितं च मृत्युजित् भवति। एतावता साधकानां कृते साधारण इदानीं राजरक्षा भवति। राजरक्षाविधानं तु भूभृतां तु प्रकाशयेत् संग्रामकाले वरदं रिपुदर्पापहं भवेत्। राज्ञां यदानीं ये केवलं भूभृतां तु प्रकाशे केवलं राज्ञां कृते प्रकाशनीयं ज्ञापनीयं भवति। यतो हि राज्ञां शत्रु इत्यादीनि न इच्छन्ति। यत् अस्माकं प्रतिभटाः अमृतत्वं प्राप्नुयात् अजेयः स्यात् इति ते न इच्छन्ति। अत एव तत् महत् गोपनीयम्। संग्रामकाले वरदं रिपुदर्पापहं भवेत्। रिपूणां दर्पं संग्रामकाले अनेन राजरक्षाविधानेन रिपूणां दर्पं प्रशमति। शिवादिनवतत्त्वानि प्रत्येकं शशिमण्डलं मध्यात् पूर्वादि ऐशान्त्यम् अमृतेशेन मंत्रितं मंत्रिणा अमृतेशेन मंत्रिणा यदा व्याधिशता किरणम् अमृतशतेन वा तदा श्वेतोपचारेण पूज्यं क्षीरघृतेन वा तिलैः क्षीरसमितिभिर्वा होमात् शान्तिः समुष्णुते। आतान वितान विन्यस्तरेखा चतुष्क कलित कोष्ठनवके। ये आतान वितान इत्यादि अनेन नव कोष्ठात्मकं यंत्रं लिखित्वा प्रत्येकं चंद्रमंडल लांछिते मध्यकोष्ठकालात् मध्यकोष्ठम् आरभ्य परितः ये कोष्ठानि सन्ति तेषु नवकोष्ठाः सन्ति। प्रागादिक्रमेण ऐष्यन्तं शिव सदाशिव ईश्वर विद्या माया काल नियति प्रकृति पुरुषतत्त्वानि नामतः उल्लिख्य कति जाता 9। एकः पुरुषः, द्वितीया प्रकृतिः, तृतीया नियतिः, चतुर्थः कालः, पंचमी माया। 9 काल, षष्ठः कालः। मते मया विद्या ईश्वर सदाशिव शिव शक्ति इत्यस्य शिवे अंतर्भाव। अत्र माया काल नियति प्रकृति पुरुषान्तानि। तत्र माया काल अत्र माया काल राग कला नियति इति रागः कला अत्र कला इति अनयोः अत्र स्वीकारः नवतत्त्वपक्षे। पुरुषतत्त्वानि नामतः उल्लिख्य सितोपचारेण मंत्रिणा यदा पूज्या क्षीरघृताभ्यां क्षीराक्तैः तिलैः क्षीराक्तसमधिभिर्वा होमो यथाशक्ति विधि क्रियते तदा व्याध्यादि अपमृत्यु शतावकीर्णम् अपि साध्य शरीरम् इति साधि। यतो हि राजरक्षायाः प्रकरणं भवति राज्ञाम् अभिषेकस्य तदानीं साध्य शरीरं स्वस्थतामेति। एवं सम्पूज्य कुम्भेतु सर्वौषधि समन्विते सितपद्ममुखोद्गारे रदनगर्भाम्बुपूरिते सर्वमंगलघोषेण शिरसि अभिषेचयेत् समुच्यते न संदेहः सर्वव्याधि प्रपीडितः। राजप्रकृतिकाः यद्यपि सर्वव्याधिना प्रपीडिताः किं न स्युः ते सर्वे अनेन मुच्यन्ते। कथं मुच्यन्ते? सम्पूज्य कुंभे सर्वौषधि पंच सर्वविधा कति औषधयः कति सन्ति? पंचपल्लवाः नवरत्नानि सप्तमृत्तिकाः पंचपल्लवम् औषधयः कति सन्ति? औषधयः कति सन्ति दिवाकर जी?
अत्र सर्वौषधि इति मुख्य मुख्य औषधयः पञ्च एव सन्ति। सितपद्ममुखोदगारे रत्नगर्भाम्बुपूरिते, सितपद्मस्य मुखे रत्नगर्भाम्बुपूरिते, रत्नगर्भः कलशः स्यात् जलेन पूरितः सर्वमङ्गलघोषेण, सर्वमङ्गलघोषः पञ्चवाद्यघोषपूर्वकं वेदस्नानादिभिः यद्वा अभिषेकमन्त्रान् पठन् शिरसि अभिषेचयेत्, शिरसि अभिषेकं कुर्यात्। समुच्यते न संदेहः सर्वव्याधिप्रपीडित ध्यात्वा परामृतं नित्यं नित्योदितमनामयं प्रक्रियान्तरस्थमृतम् अवतार्य परात् शिवात्। नित्यं परामृतं नित्योदितम् अनामयं ध्यात्वा प्रक्रियान्तस्थम् अमृतम् अवतार्य परात् शिवात्, परशिवात् तात् यत् प्रक्रिया ये अभिषेकादि प्रक्रियायां यस्य अमृतस्य उल्लेखः वर्तते तं परशिवात् आहृत्य परशिवामृतं वर्षे वर्ष इत्यादि मंत्रेभ्यः अवतार्य चतुर्नवामृताधारं चतुर्नवकं कति भवन्ति? सप्तत्रिंशत् चतुर्नवामृताधारं नवधा नवपूरितं चतुर्नव षट्त्रिंशत् अमृतस्य आधारं नवधा नवपूरितं शतार्धक्षोभितं पंचाशद्वारं क्षोभितं नित्यं षट्पञ्चैक समन्वितं षट्पञ्चभिः समन्वितं त्रिंशत् समन्वितं अनन्ताधारगम्भीरम् अष्टात्रिंशत् विभूषितं पद्मभिर्वा प्रसिद्ध्यर्थं पूर्णं तेन निरन्तरम् एवं ध्यानपरो यस्तु सभाघ्यामन्तरामृतं विक्षोभ्य कलशं मूर्ध्नि देशिको मन्त्रतत्परः अनुग्रह पदावस्थो यविषिञ्चेत् प्रयत्नतः मुच्यते न संदेहः संसाराद् दुरतिक्रमात् संसाराद् एवं विधाः ये मंत्रेभ्यः यत् चतुर्नवामृताधारम् इत्यादि आरभ्य पंचभिर्वा प्रसिद्ध्यर्थं यत् प्रोक्तं तत्सर्वं तत् किमस्ति एकैकत्र च तत्त्वेपि षट्त्रिंशत् तत्त्वरूपता यत् प्रोक्तं तेन व्यपेक्षया तो षट्त्रिंशत् तत्त्वेषु षट्त्रिंशत् कति सन्ति? यस्य ये हिन्द्यां नित्योद्योतः वर्तते प्रक्रियांत में स्थित नित्य नित्योदित अनामय अमृत परम अमृत को पर शिव से शिष्य के शरीर में उतारकर 36 तत्वों के अमृत आधार को 9 बार 9 तत्वों अर्थात 81 तत्वों से पूरित 50 अक्षरों से सुशोभित 6 5 एवं 1 से युक्त अनंत आधार के कारण गंभीर सिद्धि के लिए 38 वक्त्रों से अथवा 5 कलाओं से विभूषित कलश को ध्यानस्थ अनुग्रह पद पर स्थित आचार्य बाहर और भीतर क्षोभित कर यदि साध्य का प्रयत्न पूर्वक अभिषेक करे तो निस्संदेह दुरतिक्रम संसार से मुक्त हो जाता है, इसमें संदेह नहीं। तानि एव एकैकत्र च तत्त्वेऽपि षट्त्रिंशत् तत्त्वरूपता यत् प्रोक्तम् एकैकत्र विवादि अवनिपर्यन्तानाम् एकैकस्मिन् तत्त्वे षट्त्रिंशत् तत्त्वरूपत्वं भवति इति स्थित्या अमृतानि तेषाम् आधारम् आश्रयम् तथा नवधा यानि नवात्मक व्योम व्याप्यादि प्रक्रिया नवव्योमः भवति। नवव्योमः ज्ञायते भवता? नवव्योमः भवति नवव्योमः भवति
सर्वादो उन्मन्याकाशः समन्याकाशः व्याप्त्याकाशः शक्त्याकाशः शक्त्याकाशः अनाहताकाशः नादाकाशः नादाः नादाकाशः नादाकाशः तदनन्तरं भवति बिन्द्वाकाशः बिन्द्वाकाशः इन्द्वाकाशः आहत्य नवाक्षराणि भवन्ति नवाकाशाः नवधा यानि नवनवात्मव्योमव्याप्यादि प्रक्रिया एकाशीति पदानि तो नवगुणितं नवः कृत्वा एकाशीति भवन्ति तैः पूरितं सम्पूर्णं व्याप्तं तथा शतार्धेन पञ्चाशता आदिक्षान्तैः वर्णैः क्षोभितं व्याप्तिं भावितं तथा षड्भिरङ्गैः पञ्चभिर्वक्त्रैः एकैकेन च मूलेन सम्यगन्वितं पंचविधवक्त्रैः तत्पुरुषैः ईशान वामदेव सद्युजात घोरादिभिः एकैकेन च मूलेन सम्यगन्वितं स्वच्छन्दायुक्त साध्य मंत्र संहिता पूर्णं तदानन्दैः कालाग्न्यादि अनाश्रितान्तैः आधारैः अनन्ताधारैः भुवनैः अंतरध्यातैर्गम्भीरम् अपरिच्छेद्यं तथा अष्टात्रिंशता वक्त्रपञ्चककलाभिर्विभूषितं तेन इत्यनेन षड्विधेन अध्वना निरन्तरं पूर्णम् अतएव प्रसिद्धिः प्रकृष्टा भुक्तिमुक्तिलक्षणा सिद्ध्यर्थं प्रयोजनं यस्य तादृशेन मंत्रेण अभिमन्त्रितेन अभिषिक्तेन किं भवति मोक्षः भवति सर्वबन्धने सर्वव्याधिभ्यः सर्वेभ्यः दुरतिक्रमात् संसारात् मुच्यते विश्वोत्तीर्ण अतश्च ये अनेन अभिषिच्यते आयुर्बलं जयः कान्तिः धृतिर्मेधा वपुश्रियः सर्वं प्रवर्तते तस्य भूभृतां राज्यमुत्तमम् एवं विधया यः अभिषिक्तः तस्य किं भवति आयुः दीर्घायुर्भवति बलवान् भवति जयश्च भवति कान्तिः अपि सम्यक् भवति धैर्यवान् भवति सुमेधा भवति शरीरस्य और श्रियः सर्वं प्रवर्तते तस्य भूभृतां राज्यमुत्तमम् तत्सर्वं भूभृतां उत्तमं राज्यं प्रवर्तते प्राप्यते दुःखादितो विदुःखस्तु व्याधिमान् गतरुग भवेत् वन्ध्या तो लभते पुत्रं कन्या तो पतिमावहेत् तो अवान्तरफलम् अपि उच्यते हाँ जी अवान्तरफलम् वर्तते अधिव्याधि दुःखादितो विदुःखस्तु व्याधिमान् गतरुग भवेत् वन्ध्या तो लभते पुत्रं कन्या तो पतिमावहेत् आवहेत् एतत् कलशाभिषेकात् सर्वोऽभीष्ट अभीष्टफलम् आप्नोति इत्यर्थः यदाह यान्यान्यसमीहते कामात् तान् सर्वान् ध्रुवमाप्नुयात् लौकिकान् पारमार्थिकः लाभस्तु भवत्येव ऐहिकम् अपि कामं यत् समीहते तत्सर्वं प्राप्नोति अभिषेकस्य माहात्म्यं विधानविहितस्य तु कथितं ते मया देवी प्रजानामितकाम्यया अन्यशास्त्रोपचारेण शान्त्यरहो भवेत् सर्वशान्त्यरः इति शब्दः ऐषः एवं स्थूलं विधानं तु सूक्ष्मं चैवाधुना शृणु अच्छा सप्तमी अधिकारे सूक्ष्मम् अनुत्तमं ध्यानं वक्ष्यति ऋतुचक्रं स्वाराधारं त्रिलक्षं व्योमपञ्चकं ग्रन्थि 12 संयुक्तं शक्तित्रय समन्वितं धामत्रय पथाक्रांतं नाड़ीत्रय समन्वितं ज्ञाता शरीरं सुश्रोणि दशनाड़ीपथावृतं 270 साधुकोटित्रयेण तु नाड़ीवृन्दैः समाक्रान्तं मलिनं व्याधिभिर्वृतं सूक्ष्मध्यानामृतेनैव परेण एव उदितेन तु आप्यायं कुरुते योगी आत्मनो वा परस्य च दिव्यदेहः भवति सर्वव्याधिविवर्जितः इति इतः अग्रे श्वः अध्येष्यामः द्वारेशा नवरन्ध्रकारदयगो वास्तुर्गणेशो मनः शब्दाद्या गुरवः समीरदशकं
त्वाधारशक्त्यात्मनः चिद्देवोऽथ विमर्शशक्तिसहितः षाड्गुण्यमङ्गावलिः लोकेशः करणानि यस्य महिमा तं नेत्रनाथं नमः तं नेत्रनाथं स्तुमः। अद्य कः अध्यायः? नवमः। नारायणः परो व्यक्तादण्डमव्यक्तसम्भवः संभवम् अण्डस्यान्तस्तुमो इमे लोकाः सप्तदीपा च मेदिनी। नवमोऽध्याय दशमोऽध्यायः नवमः अस्माभिः अधीतं वर्तते वा? संहृतिचक्रं संहृतिचक्रं वधितं त्रैविध्यं संहृतिचक्रस्यपि अधीतम् आसीत्। यथा एको नटो भावैर्नानारूपैर्विभज्यते तथा संकल्प एवैकस्तैस्तैर्भैरभेदैर्विभज्यते। यथा शैलूषः नटः तन्तम् आकृतिं गृह्णाति तद्वत् संकल्पः एक एव संकल्पः अर्थात् भगवान् सुदर्शनः नानाविधाकृतिः विभ्राजते राजते। नारदोवाच पठ्यताम्। भगवन् देवदेवेश भगवन् देवदेवेश भवानी जीवितेश्वर लोकनाथ जगन्नाथ देवानामभयप्रद नमस्ते त्रिपुरघ्नाय तत्त्वविज्ञानसिन्धवे दशाव्ययाय ते नित्यं षडङ्गाय नमो नमः। यदेतदुदितं नित्यं जगत्कारणमव्ययं यच्चाधारतया प्रोक्तं संकल्पाख्यं सुदर्शनं तदेतदखिलं देव विष्णुसंकल्पजृम्भितं समासव्यासरूपेण तत्त्वतो मे वधारितम्। प्रमाणरूपम्। इदानीं श्रोतुमिच्छामि। एतावता यत् प्रोक्तं यदेतद् जगत् कारणम् अव्ययं यत् नित्यं जगतः कारणं नित्यं यश्च जगदाधारः शुद्धेः शुद्धसृष्टेराधारः शुद्धेतरसृष्टेराधारः यत् सुदर्शनं परब्रह्मणः नारायणाख्यस्य परब्रह्मणः संकल्परूपं सुदर्शनं यत् प्रोक्तम् एतावता नवमोऽध्यायपर्यन्तं तदेतदखिलं देव विष्णुसङ्कल्पजृम्भितं समासव्यासरूपेण तत्त्वतोमेव धारितं। तत्सर्वं विष्णोः सङ्कल्पात् एव सम्पूर्णं विनिर्गतं। तत् मया समासव्यासरूपेण समासः भवति संक्षेपेण व्यासः भवति तत्र विभागरूपेण विस्तारेण मया तत्त्वतः अविधारितम्। इदानीं श्रोतुमिच्छामि विस्तरेण अंतकान्तकः अंतकस्य यमस्यपि अंतकः कालकालं श्रोतुमि विस्तरेण अंतकान्तक हि अंतकान्तक भगवान् शिव किं तत् प्रमाणमित्युक्तं कीदृशं किंविधं च तत् किमर्थं किमयं देव तन्मे विस्तरशो वद वक्ता सर्वस्य गुह्यस्य त्वदन्यो नैव विद्यते। तो यत् एतावता यत् भवता यत् प्रतिपादितं तत् तस्मिन् तस्य सद्भावे किं प्रमाणं कीदृशं प्रमाणम् और कतिविधं प्रमाणं भवति प्रत्यक्षानुमानागमादीनि कीदृशं कतिविधं तत्सर्वं किमर्थं किमयं तत्सर्वं मे विस्तरशः वद यतो हि अस्य प्रमाणस्य भवद्व्यतिरिक्तः कश्चित् अस्य निर्णायकः प्राप्तुं दुर्लभः न भविष्यति। प्रमाणनिरूपण प्रतिष्ठा पठ्यताम्। प्रमाणनिरूपण प्रतिष्ठा प्रमाणविभागः प्रमाणनिरूपण। इदानीं श्रोतुमिच्छामि विस्तरेणान्तकः भैरभूतिन्यः शृणु नारदतत्त्वेन प्रमाणस्थितिमव्ययाम् शृणु नारदतत्त्वेन प्रमाणस्थितिमव्ययां विश्वं यत्रैव विश्रान्तं सदेवासुरमानुषं प्रमाणस्वरूप मध्यमो यः ससङ्कल्पः यस्य संकल्पो विष्णोः सृष्टवतो जगत्
शाश्वते तिष्ठति व्यक्तं जगन्मार्ग इति दृशः तत् प्रमाणमिति प्रोक्तं स्थितिचक्रं महामुने। तद् प्रमाण विभागः। प्रमाणे नारद तत्वेन प्रमाण स्थितिम अव्ययम विश्वम यत्रैव विश्रांतं देवासुरं मानव इत्यादि जगद यत्र विश्रांतं जगदाधारत्वात् तत्र मध्यमो यः संकल्पो विष्णु सृष्टवतो विष्णोः जगतः सुशिक्षया यदानीं जगत् जगत् जगन् किं भवति स भगवान् सृष्ट्वेदं जगत् तस्य च स्थितिं चिकीर्षुः तस्य यः मध्यमः संकल्पः शाश्वते तिष्ठति व्यक्तं जगन्मार्ग इति दृशं मार्गं तिष्ठति तत् प्रमाणमिति प्रोक्तं स्थितिचक्रं महामुने। तत् ये स्थितिचक्रं पुरा स्थितिचक्रस्य वर्णनम् आगतं उदयचक्रं षड्विध अनन्तविध चक्रेषु एकं स्थितिचक्रम् अपि आसीत्। महाविभूतिचक्रं शक्त्यादिचक्रं संहृतिचक्रं महाविभूतिचक्रम् एव स्थितिचक्रं स्थितिचक्रम् एव तत्र प्रमाणम् इति प्रोक्तं। समष्टिव्यष्टिभावेन तद्विरूपं भाव्यते। प्रमाणं द्विप्रकारं भवति समष्टिप्रमाणं व्यष्टिप्रमाणं च। समष्टिप्रमाणं किम् ऐक्यरूपेण संकल्पो यः सर्वविषये स्थितः महास्थितिमयं चक्रं तदेतत् कीर्तितं मुने। ऐक्यरूपेण संकल्पः ये सर्वत्र समष्टि सर्वत्र सर्व प्राणिजातिषु ऐक्यरूपेण यः संकल्पः स्थितः सर्वविषयस्थितिः संकल्पः सर्वविषयस्थितिः महास्थितिमयं चक्रं तदेतत् कीर्तितं मुने। ये भवति समष्टिप्रमाणं। तत्त्वयत्ता समस्तात्मन् यस्मिन् आयतते खिला प्रातिस्विकी व्यवस्थाया प्रमाणं समष्टि प्रमाणं सर्वविषये ऐक्यरूपेण यः संकल्पः स्थितः तत् समष्टि प्रमाणं। व्यक्ति प्रमाणं त्वत्ता इयत्ता समस्तात्मन् तत्त्वीयत्ता तत्त्वस्य इयत् तत्ता इयत्ता इति पाठः समीचीनं वर्तते। तस्य भावः तत्ता तत्र जाति गुणादि निर्देशः इयत्ता परिमाणादि निर्देशः इयत्ता तत्ता इयत्ता समस्तात्मन् यस्मिन् आयतते खिलः यस्मिन् व्यष्टि शरीरे आयतते प्रातिस्विकी व्यवस्था प्रतिव्यक्ति या व्यवस्था भवति सा व्यष्टि प्रमाण रूपम्। परिणाम क्रिया साध्य स्थान रूपादि गोचरा तद्वद व्यष्टि मये चक्रे प्रमाणे सा व्यवस्थिता। ये आगमेषु आगमस्य एव प्रमाणत्वात् तत्र प्रमाणान्तरस्य अस्मिन् विषये किं प्रमाणम् इति न ऊहनीयं, नो चेत् अनवस्था भविष्यति। यतोहि अहिर्बुध्न्याः भगवान् प्रमाणस्य एवं विधा विभागः व्यष्टि समष्टि विभागं विभागं ज्ञापयति। अतएव प्रमाणत्वेन इत्येवस्य प्रामाणिकत्वं। यस्य प्रमाणं न भवेत् प्रमाणं कस्तस्य कुर्यात् वचनं प्रमाणं वेदा प्रमाणा श्रुतय प्रमाणा यस्य मतं प्रमाणं यस्य प्रमाणं न भवेत् प्रमाणं कस्तस्य कुर्यात् वचनं प्रमाणं। यस्य प्रमाणम् एव प्रामाणिकं नास्ति तस्य प्रमाणं किं भविष्यति, तस्य वचनं कः प्रमाणीकरोति, न कोऽपि। अत्र प्रमाणं किं वर्तते, हरिबुद्ध्यः भगवान् एव अत्र प्रमाणं। सैव प्रमाणत्वेन किं करोति, व्यष्टि और समष्टि इति प्रमाणं द्विधा भवति इति अनेन निर्धारितं। परिणाम क्रिया साध्य स्थान रूपादि गोचरा तद्वद व्यष्टिमयी चक्रे प्रमाणे सा व्यवस्थिता। परिणाम क्रिया साध्य स्थान रूपादि गोचरा परिणाम गोचरा क्रिया गोचरा परिणाम गोचरा क्रिया गोचरा साध्य गोचरा स्थान गोचरा रूप गोचरा इत्यादि यत् व्यष्टि चक्रे ये प्रमाणत्वेन या व्यवस्था सा किं प्रातिस्विकी व्यवस्था व्यष्टि चक्रे एवं विधा व्यवस्थिता वर्तते।
एकचेष्टादिको योऽर्थो यश्च सृष्ट्यादिलक्षणाः शास्त्र शास्त्रार्थ तत्साध्य व्यवस्था तमाच यो मुने वासुदेवादिके व्यूहे स्वसंकल्प संभवः तदाद्यं भगवद्रूपं चक्रं स्थितिमयं महत् प्रमाणं येन तत्सर्वम् इयत्तां प्रतिपद्यते। तो आदौ व्यष्टि प्रमाणे या व्यवस्था वर्तते ताम् अनुद्य एकचेष्टादिको योऽर्थो यस्य सृष्ट्यादिलक्षणः शास्त्र शास्त्रार्थ तत्साध्य व्यवस्थात्मा च यो मुने वासुदेवादिके व्यूहे तत्सर्वं स्थितिचक्रे यत् प्रोक्तं तत् इयत्तां प्रतिपद्यते। एतावता किं व्यष्टि प्रमाणं प्रतिपादितम्। यच्च तत् परमं व्योम दिव्यसंभोगलक्षणं स्थितिप्रमाणरूपेण तत्संकल्पेन वै हरेः अनियत्तम् असंकोचम् अनन्तं व्यवतिष्ठते अचेतनानां तत्त्वानां यासायोनिः परामुने कालकाल्यमयी शक्ति इयत्ता तत्त्रिधा परा स्वरूप कार्यभावादौ सा प्रमाणनिबन्धना नियतिः काल इत्येते द्वे कालस्य विधेमते शुद्धाशुद्धमयी मध्ये यः पुमान् कूटवस्थितः नानाजीव महायोनिस्तस्य या स्थितिरव्यया इयत्ता सा या च सा चक्रे प्रमाणे व्यवतिष्ठते इयत्ताया विधाया च कलाकाष्ठादिगोचरा सा प्रमाणमयी चक्रे सर्वाप्यायतते मुने सर्वव्याप्य आयतते मुने सत्वादीनां स्वरूपं यद् या प्रवृत्तिः फलं च यत् इयत्ता तत्र सर्वत्र सा प्रमाण सुदर्शना यद्रूपत्रिदयं बुद्धिर्धर्माद्याया च विक्रिया व्यापार स्पंद निर्णीत निर्निमेषा च योखिलः यो अत्र इयत्ता भावो इयत्तामयो भावः स प्रमाण सुदर्शनात्। तत्र सुदर्शनस्य एव महाप्रमाणत्वम् इति प्रतिपाद्य तस्यैव इदानीं प्रतिपादनं क्रियते विस्तरेण। तच्च यत्तत् परमं व्योम दिव्यसंभोगलक्षणं स्थितिप्रमाणरूपेण तत्संकल्पेन वैहरे अनियत्तम् असंकोचम् अनन्तं व्यवतिष्ठते। स्थितिप्रमाणरूपेण तत्संकल्पेन अनियत्तं तत्र नियत्यादिसंकोचः तत्र असंकोचम् अनन्तं व्यवतिष्ठते अनन्तरूपेण सह सतो व्यवतिष्ठते। अचेतनानां तत्त्वानां यासा योनिः परामुने कालकाल्यमयी शक्तिर्यत्ता तत्त्रिधा परा। ये काल्यकालमयी या शक्तिः वर्तते अचेतनानां तत्त्वानां या योनिः या कारणभूता शक्तिः सा त्रिविधा। स्वरूप कार्यभावादौ सा प्रमाणनिबद्धना एकः काल नियतिः द्वितीयः कालः कालस्य द्वे भेदे शुद्धाशुद्धमये स्थिता शुद्ध अशुद्धाशुद्धमये मध्ये यः पुमान् कूटवस्थितः नानाजीवमहायोनिः तस्य या स्थितिरव्यया। एका नियतिः एकः अपरा कालः एक शुद्धः त्रिधा वर्तते कूटवत् एतेषां त्रिसॄणां मध्ये शुद्ध अशुद्धमये मये इत्यस्य अनयोर्मध्ये यः पुमान् कूटवस्थितः कूटवत् नाम निर्लिप्तः साक्षिवत् स्थितः नानाजीवमहायोनिः तस्य या स्थितिरव्यया इयत्ता या च सा चक्रे प्रमाणे व्यवतिष्ठते इयत्ताया भिधाया च कलाकाष्ठादिगोचरा सा प्रमाणमयी चक्रे सर्वाप्य आयतते मुने। अस्य सर्वाप्यायतते इत्यस्य हिन्द्याम् अनुवादः। ये एतावता स्पष्टं भवति न वा? क्यों जी कृष्ण महाभाग? स्पष्टं सर। ये व्यष्टि प्रमाणम् उक्त्वा समष्टि प्रमाणम् इदानीं त्रिविधं भवति तस्य या शक्तिः त्रिविधा या शक्तिः भवति तस्य इदानीं विवेचनं भवति। सा शक्तिः कलाकाशादिगोचरा शक्तिः सा प्रमाणमये चक्रे सर्वाप्यायतते मुने। यदि त्रिविधा चक्रं भवति प्रमेयमयं प्रमात्रमयं प्रमाणमयं प्रमाणमये चक्रे सर्वापि आयतते मुने सर्वं व्याप्य तिष्ठति। आयत्तं भवति व्याप्तं भवति। 21 श्लोकस्य हिंदी अनुवादः पठ्यते। ये मुने वह सब उस प्रमाण में चक्र में रहता है
सत्वादि गुणों का स्वरूप, उसकी जिस प्रकार की प्रवृत्ति और उसका जो फल, इन सब की उनमें इतनी यत्ता है कि वह सब सुदर्शन से प्रमाणित है। यदरूप त्रितयं बुद्धिर धर्माद्या याचत विक्रिया व्यापार स्पंद निर्णीति निर्निवेशा च योखिलः यो त्रेय अत्र यत्तामयो भावः सप्रमाण सुदर्शनात्। तो सुदर्शन भूतात् प्रमाणात् किं भवति? इयत्ता सर्वत्र इयत्ता यद् भवति सत्वादीनां या इयत्ता नाम ये देशनिर्देशात् देशपरिच्छेदः इयत् रूपम् इयन्मानं यद् भवति इयत्ता तत्र सर्वत्र सा प्रमाण सुदर्शनात्। यद्रूप त्रितयं बुद्धिर्धर्माद्या बुद्धेः त्रिविधं धर्मादि यत् रूपं भवति या च बुद्धिर्विक्रिया भवति व्यापार स्पंद निर्णीतिः व्यापार व्यापारः बुद्धेः स्पन्दनं बुद्धेः निर्णीतिः निश्चयात्मिका ध्यवसायाः निर्निमेषात्मा अर्थात अनियमित अपरिनिमेष दृक्शक्तिः यत्किमपि भवति यो अत्र इयत्तामयो भावः एषु यत्किमपि इयत्तामयः भावः भवति तत्सप्रमाण सुदर्शनात् तत्सर्वं सुदर्शनात् प्रमाणभूतात् तत्सर्वं सिद्ध्यते। अभिमानो द्विधायोऽपि संरम्भो योऽप्यहङ्कृतेः यश्च कामादिको भावः तत्रे यत्स्थितिश्चया सा प्रमाणमये चक्रे संकल्पेऽस्मिन् सुदर्शने पंचानां पंचकं यच्च संकल्पानाम् अवस्थितं तादृशं च विकल्पानां तदेतद्द्वितयं मुने इयत्ताया स्थिता व्याप्य सा प्रमाण सुदर्शनात्। पंचानां पंचकम् इत्यस्य पंचविंशति श्लोकस्य हिन्द्यां कीदृशो अनुवादः? पंचक्षेत्र संकल्पः इयत्ता संकल्प, ये मुने 5 प्रकार के संकल्पों का पंचक ये दोनों जिसमें इयत्ता रूप से व्याप्त होकर स्थित है। अस्य टिप्पण्यां पंचविधः संकल्पः किम् इति न लिखितम्। व्यापार स्पंदन निर्नीतिः निर्निमेषात्मा व्यापार विक्रिया व्यापार स्पंद निर्णीति निर्निमेषा द्विप्रकार अहंकारः संरम्भः तृतीयः कामादिकः चतुर्थः भावः तत्रापि यत्तास्ति यदि चत्वारि एव सन्ति। पंचानां पंचकं यच्च संकल्पानाम् अवस्थितं तादृशां च विकल्पानां तदेतद् द्वितयं मुने द्विविधं विकल्पः यत्ता या स्थिता व्याप्य सा प्रमाण सुदर्शनात्। सुदर्शनात् ये सर्वाधिष्ट सर्व प्रेरकात् सुदर्शनात् तत् प्रमाणं भवति प्रमाणीक्रियते। तानवं पाटवं यच्च यच्चालोकन पंचकं तानवं विस्तृत तनु विस्तारे इति धातु तानवं पाटवं पटुतायाः गति इत्यादीनां पाटवं यच्चालोचन पंचकम् आलोचनं शांतघोरादिकं रूपं यच्च धीन्द्रिय बुद्धीन्द्रिये धीन्द्रियादिषु यत् शांतघोर रौद्र इत्यादि रूपं भवति। वचनादान विक्रांतिर मोदोत सर्गमयं च यत् शांतघोरादिकं रूपं यत् कर्मेन्द्रिय पंचके। येषु आलोचन पंचकं तानवं पाटवं शांतघोरादि रूपं धीन्द्रिय पंचके श्रोत्रचक्षुजिह्वा इत्यादिषु जिह्वा घ्राणादिषु वचनादान विक्रांति वचनादान गमन विसर्ग आनंद अनुदान हान उपादान विसर्गात्मकं यत् कर्मेन्द्रिय पंचके या शांत घोरादि रूपं भवति। तत्र यत्तामयं रूपं यच्च स्थितिमयं वपुः यत्र वपुः शरीरस्य स्थितिमयं यत्तामयं रूपं भवति। यत्तामन्ये कालसंकुचितं रूपं भवति। प्रमाणे वैष्णवे सर्वं
तत्संकल्प सुदर्शने, तो तत्सर्वं सुदर्शनात् सर्वं प्रमाणं व्यूहावकाश लघुता चेष्टा प्रेरण शोषणं व्यूहावकाश व्यक्ताद्र स्नेह क्षुद्रत्वमप्युत स्थैर्य पार्थिव काठिन्य मित्येतद् भौतिकं वपुः एक द्वि त्रि चतुः पंच गुण व्यूहमयी स्थिति। ये गुणव्यूह व्यूह व्यूह अवकाशः व्यूहावकाश व्यक्त आर्द्र स्नेह क्षुद्रत्व इत्यादि स्थैर्यं पार्थिव काठिन्यम अग्नि इत्यादि इत्यादीनां आकाशस्य एकः वायोः द्विः अग्निः जलस्य चतुः पृथिव्याः पञ्च। यदि गुणानां व्यूहः भवति ये अस्माभिः तत्र अराणां तस्य आधाराधे यत् प्रोक्तं यत् तत्र अधीतं कस्मिन् चक्रे एकस्मिन् षडर्चक्रे सहस्रारचक्रे नानाविधचक्रेषु यत् अस्माभिः अधीतं तत् पञ्चगुणमयी व्यूहमयी स्थितिः यैः तद्व्याप्य स्थिते यत्ता सा प्रमाण सुदर्शना। या इयत्ता तत् पंचगुण पंचभूतमय पंचगुण व्यूहं व्याप्य या इयत्ता स्थिता सा प्रमाण सुदर्शनात्। तो प्रमाण सुदर्शनात् तस्य इति अस्य स्थितिः सिद्धिर्भवति। तत्वे तत्वे च मर्यादा या शाश्वत अवस्थिता सा प्रमाण चक्रस्य संकल्पस्य हरेर्गति इतीयं स्थिति मर्यादा इयत्ता चक्रे प्रकीर्तिता विष्णु संकल्प संभूता स्थितिमन्यां मुने शृणु प्रतिबंध निरासेन या स्वभाव गतिर्मुने तत्त्वानां तात्विकानां च सा स्थिति कथ्यते मुने। तो तत्त्वानां या शाश्वत अवस्थिता या मर्यादा भवति सा प्रमाण चक्रस्य संकल्पस्य हरेर्गतिः। प्रमाण चक्रस्य संकल्पस्य संकल्पः हरेः संकल्पः कः? सुदर्शनम्। सुदर्शनात् तस्य गतिर्भवति इतीयं स्थितिमर्यादा इयत्ता चक्रे प्रकीर्तिता। स्थितिमर्यादा अस्मिन् चक्रे इति यावत् प्रकीर्तितं। तत् कीदृशी वर्तते? विष्णुसङ्कल्पसम्भूता। भिन्नं प्रकरणं विष्णुसङ्कल्पसम्भूतां स्थितिमन्यां शृणु मुने शृणु। एतावता स्थितिमर्यादा प्रोक्तं। तदनन्तरं विष्णोः सङ्कल्पात् या स्थितिः सम्भूता तस्य विवरणं श्रूयतां। भगवान् कथयति ऐरवदन्यः नारदाय प्रतिबन्धनिरासेन या स्वभावगतिर्मुने तत्त्वानां तात्विकानां च सा स्थितिः कथ्यमुने। स्थितिः किं नाम? स्थितिः प्रतिबन्धनिरासेन स्वभावगतिः स्वभावे स्थातुं ये प्रतिबन्धाः सन्ति तेषां निरासेन या स्वभाव या गतिः प्राप्यते स्वाभाविकी गतिर्भवति तत्त्वानां तात्विकानां च। या तत्त्वानां या गतिर्भवति प्रतिबन्धनिरासेन तात्विकानां तत्त्वे भवः तात्विकाः तेषां वा या स्थितिर्भवति यद्भवति या गतिर्भवति तस्य गतिर्नाम स्थितिः। स्थितिः स्पष्टं जातम्। गुणान्तरानुग्रहेण यः सत्त्वोन्मेष ऊर्जिताः धर्मज्ञानादिरूपौसौ सुदर्शनसमीरितः परिमाणविशेषस्य बोध्यस्त्रैलोक्यधारकः शनैराचर्यमाणवसौ सत्वोज्ज्वलित बुद्धिभिः विभर्तिरोदसी शश्वत अन्नवृष्ट्यादि दानतः। सा स्थितिः किं करोति? गुणान्तरानुग्रहेण यः गुणात् अंतर्गुणान्तरा अस्य अनुग्रहेण यः सत्वोन्मेष ऊर्जिताः विशुद्धसत्त्वस्य उन्मेषेण यः स्फूर्जिताः बलवान् भवति सा स्थितिः। तो कथं भवति? धर्मज्ञानादिरूपाः असौ सुदर्शनसमीरिता। तस्य नाम धर्मज्ञानादिरूप सुदर्शन इति तस्य नाम भवति।
परिणामविशेषस्य बोध्यस्त्रैलोक्यधारकः सः त्रैलोक्यधारकः विशेषपरिणः सः सुदर्शनः त्रैलोक्यधारकः परिणामविशेषः शनैराचर्यमाणोऽसौ सत्त्वोज्ज्वलितबुद्धिभिः बिभर्ति रोदसी शश्वन्नन्नभृष्टादिदानतः। तो स आचर्यमाणः सत्त्वेन येषां बुद्ध्यादीनि उज्ज्वलितानि सन्ति तेभ्यः आचर्यमाणः रोदसीम् आकाशं दिशां वा विभरति पूरयति अन्नवृष्ट्यादिदानतः सदैव अन्नवृष्टि इत्यादिदानेन स रोदसीं विभरति पूरयति। गुणान्तरानुग्रहेण तमसो यः स उद्यमः अधर्मादिस्वरूपौ सौ विष्णुसङ्कल्पचोदितः। तो एतावता शनैः सत्त्वोज्ज्वलितबुद्धिभिः या अन्नवृष्ट्यादिदानतः धर्मज्ञानादिरूपः त्रैलोक्यधारकः सः किं भवति सः ऊर्जितः उन्मेषः सुदर्शन नामधेयः भवति। तमसः य उद्यमः भवति गुणान्तरानुग्रहेण अधर्मादिस्वरूप तमसः अधर्मादिस्वरूप अधर्मः अज्ञानम् अनैश्वर्यं धर्मज्ञानादि धर्मज्ञान वैराग्य ऐश्वर्यं ये भवन्ति किं सत्त्वेन उज्ज्वलितबुद्ध्या तमसा भवन्ति अधर्मः अज्ञानम् अवैराग्यम् अनैश्वर्यं च। तो शनैराचर्यमाणोऽसौ तमो मलिनबुद्धिभिः अन्नवृष्ट्यादि नाशेन विनाशयति रोदसी। रोदसी किं भवति? द्यावा पृथ्वीं विनाशयति। सत्त्वस्योपद्रवः शश्वदतो अन्यस्मात् गुणद्वयात्। उपद्रवः शश्वत अत्र गुणद्वयात् राजसात् तामसात् च सत्यस्य उपद्रवः शश्वत। अस्य हिंदी पठ्यते शश्वत। शश्वतो अन्यस्मात् गुणद्वयात् धर्म संस्थापनायाथ निरसिष्यन् अधार्मिकान्। उस समय रज और तम इन दो गुणों के कारण सत्व गुण उपद्रव दब जाता है, तब धर्म की संस्थापना के लिए तथा अधार्मिकों के विनाश के लिए स्वयं विष्णु ईश्वर जनार्दनत्व दुष्टों के दमन के रूप में उत्पन्न होते हैं। धर्म संस्थापनायाथ निरसिष्यन् धार्मिकान् जनार्दनत्वम् ईशानो तदा विष्णु प्रपद्यते। तदानीं जनार्दन इति भवति। युक्त्यापि जनान् नर्दयति इति जनार्दन दमन नर्दयति नर्दयति दुष्टान् जनान् नर्दयति जनार्दन। जनार्दनत्वम् ईशानो यदा विष्णुः प्रपद्यते तदा देवस्य संकल्पः सुदर्शन समापय। तदानीं देवसुदर्शन इत्यविधः देवस्य संकल्पः किं भवति? प्रभवति। ये किं भवति? श्रीमद्भागवते वर्तते दशमस्कन्धस्य समापने यन्नामा मंगलघनं श्रुतमत गदितं यत्कृतो गोत्रधर्मः। स्मर्यते न वा? यन्नामा मंगलघनं श्रुतमथ गदितं यत्कृतो गोत्रधर्मः। यन्नामा मंगल अस्य पूर्वम् एकः वर्तते यत्कृतो गोत्रधर्मः शीलेतो अन्यथार्था तीर्थं चक्रे नृपोनं यदजनि यदुषुः स्वसरित्पादशौचं। तीर्थं चक्रे नृपोनं यदजनि यदुषुः स्वसरित्पादशौचं। अग्रे किं भागवतं वर्तते तत्र अवलोक्यते। तीर्थं चक्रे नृपोनं यदजनि यदुषुः स्वच्छरित्पादशौचं। तीर्थे श्रीर्यतो अन्यथार्था यन्नामा मंगलगनं श्रुतमधगदितं यत्कृतो गोत्रधर्मः। श्रीकृष्णस्येतत् न चित्रं क्षितिभरहरणं कालचक्रायुधस्य
कालचक्ररूप यत् आयुधः भगवतः वर्तते तस्यैव सुदर्शनं नाम। कालचक्रे एव सुदर्शनं। कालचक्रे श्रीकृष्णस्य एतत् न चित्रं क्षितिभरहरणं कालचक्रायुधस्य। तदा देवस्य संकल्पः सुदर्शनसमाह्वय आयुधादिस्वरूपेण आकारत्वं प्रतिपद्यते। चक्रलाङ्गल सौनन्द शङ्खशार्ङ्ग शरात्मना खड्गकीटकरूपेण पाशाङ्कुशपरस्पृधैः दण्डकुन्तस्वरूपेण दम्भोलिमुसलात्मना शतवक्त्राग्निरूपेण कुन्तशक्तिमयात्मना तथा शूलस्वरूपेण खरवाङ्गाद्यायुधात्मना खरवाङ्ग खट्वाङ्ग इति आयुधात्मना एवं नानाविधैः रूपैः तत्सङ्कल्पविकल्पितैः। शस्त्रव्यूह कथं भवति? देवस्य संकल्पः आयुधादिस्वरूपेण आकारत्वं प्रतिपद्यते। भगवान् कृष्णः कालचक्रायुधः, कालचक्र एव आयुधं आयुधः यस्य स कालचक्रायुधः। तेन आयुध इत्यस्य व्युत्पत्तिः को वर्तते? स्वामी तत्र वर्तते आयुं दधाति, आयुषं दधाति इति नेत्रतन्त्रे वर्तते। आयुधः आयु ददाति अत्र आयुधादिस्वरूपेण आकारत्वं प्रतिपद्यते। तैव सुदर्शनः नानाशस्त्रादिरूपेण शङ्खभृदनन्दकी चक्री शार्ङ्गधनवागदायुधः सर्वप्रहरणायुध ओम नमो इति सर्वप्रहरण आयुधादिरूपेण एक एव भगवान् सुदर्शनः तत्तत् आयुधरूपं विभरति। आकारत्वं प्रतिपद्यते। तो तत् चक्ररूपेण प्रसिद्धं लाङ्गल, ये हल मुसल हल इति लाङ्गलरूपिणी सुनन्दः किं भवति? मुसलः शङ्खरूपेण शार्ङ्गरूपेण बाणरूपेण खड्गरूपेण खेटकपाशरूपेण खेटकः किं? खेटकरूपेण खेटकः भवति ये फेट इति नामधेयः, यस्य आङ्ग्लभाषायां कटपर्ट् इति कथ्यते। खेटकरूपेण पाशाङ्कुशपरश्वदे पाश अंकुश परशु दंड कुन्तकश्चित् कण्टकाकारः गोलकं भवति, तस्य चालनेन विसृज्यते शत्रूणां उपरि। दम्भोली वज्रं मुसलात्मना, तत्र मुसलः अन्यत् किमपि भवति। वज्र एव दम्भोली मुसलात्मना शतवक्त्राग्निरूपेण कुन्तशक्तिमयात्मना तथा शूलस्वरूपेण खट्वाङ्गादि आयुधात्मना एवं नानाविधैः रूपैः तत्तत् संकल्प विकल्पितैः उदेति सुदर्शनः। उदेति जगतो वृद्ध्यै। किमर्थम् उदेति? जगतः अभिवृद्ध्यर्थं, कल्याणाय। नारायणकराश्रयी। ये कति शस्त्राणि सन्ति गण्यताम्? 1 2 3 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 भुजः अपि भगवता नारायणस्य कश्चित् स्वरूपः वर्तते। 20 भुजः। उदैति जगतो विद्ये नारायणकराश्रयी इति शस्त्रमयो व्यूहो लेशतस्ते निदर्शितः अपरोस्त्रमयो व्यूहः सौदर्शन उदीर्यते। एतावता शस्त्रमयः व्यूहः प्रोक्तम्। शस्त्राणि भवन्ति करे विधृत्य ये प्रहिर्यते ते शस्त्राणि भवन्ति। दूरात् प्रक्षिप्य ये प्रयुज्यन्ते ते भवन्ति अस्त्राणि। तो एतावता शस्त्रमयः व्यूहः, तदनन्तरम् अस्त्रमयः व्यूहः।
रूपमास्थाय दिव्यं तद अंगप्रत्यंगभूषणं ब्रह्मक्षत्रादिभावेन सुखबाहुरुपादत ब्रह्मास्त्रादिमयं व्यूहं प्रवर्तक निवर्तकम् प्रवर्तनं निवर्तनं च ब्रह्मास्त्रं भवति बहुधा ज्ञायते ब्रह्मास्त्रं किं भवति हा? ब्रह्मास्त्रं हा। किं भवति अत्र ब्रह्मास्त्रं दिवाकर जी ब्रह्मास्त्रं जानाति ब्रह्मास्त्रं बाणसदृशम् एव। नहीं ब्रह्मास्त्रं भवति विपरीतं गायत्र्याः विपरीतं जपः 2 लक्ष परिमितं कृते सति पुरश्चरणविधानेन तद्ब्रह्मास्त्रं भवति धियादचो प्रणो यो योधि हिमधिस्य व दीर्घो भा अन्यरेर्भवितु सा स्वभुवा वर्तते 2 लक्षवारं जपते सति ब्रह्मास्त्रं निर्मीयते तो अनेन प्रवर्तनं भवति और सकृत अस्य गायत्र्याः तत्सवितुर इत्यादि रूपेण जपेन निवर्तनं सृजत्यशेषरक्षार्थं षष्टिद्वितय सम्मतम् षष्टिद्वितय इत्यस्य को अर्थः षष्टि द्वितीय 120 है। हाँ सृजत्यशेषरक्षार्थं ब्रह्मास्त्रादिमयं ब्रह्मास्त्र आदि इत्यनेन ब्रह्मास्त्रं वैष्णवास्त्रं रौद्रास्त्रं पाशुपतास्त्रं अघोरास्त्रं ऐन्द्रास्त्रं वारुणास्त्रं कति सन्ति बहुविधाः सन्ति आग्नेयास्त्रं यामास्त्रं और कति वायव्यास्त्रं येषां प्रवर्तक निवर्तकत्वं एतेषां रूपमास्थाय दिव्यं तदंग प्रत्यंगभूषणं ब्रह्मक्षत्रादिभावेन श्रीचरणः बाहुर्वहाँ जी श्रीचरणः हिंदी भाषायां षष्टि द्वितीयस्य द्विषष्टि इति अच्छा द्विषष्टि 62 अच्छा षष्टिद्वितय सम्मतं अस्त्राणि सन्ति किन्तु षष्टि रूपमास्थाय दिव्यं तदंग प्रत्यंगभूषणं ब्रह्मक्षत्रादिभावेन मुखबाहुरुपादत दिव्यं रूपम् आस्त्राय आश्रित्य भगवान् सुदर्शनः ब्रह्मक्षत्रादिभावेन मुखबाहुरुपादतः ब्राह्मणस्य मुखमासीत् इत्यादि रूपेण ब्रह्मक्षत्रविडन्तिमः इति रूपेण यः मनुष्याकृतिः वर्ण तस्मै वर्णात्मने नमः महाभारते यत्र गीतं तस्मै वर्णात्मने नमः तो ब्रह्मक्षत्रादिभेदेन तत्तद् रूपं धारयति और ब्रह्मास्त्रादिमयं व्यूहम् एते ब्राह्मणोचितं ब्रह्मास्त्रं भवति तत् क्षत्रियादीनां पृथक् पृथक् अस्त्राणि सन्ति क्षत्रियादिवर्णानां तेषां प्रवर्तनं निवर्तनं तत्सर्वम् अशेषरक्षार्थं सुभक्तानां रक्षार्थं षष्टिद्वितय सम्मतं 62 परिमितानि अस्त्राणि सन्ति इत्येव अस्य अभिप्रायः प्रजापति पितृब्रह्म देवेभ्यः तथा तथा ये ब्रह्मास्त्रं मया केवलं प्रसंगवशात् उल्लिखितं विपरीतं गायत्रीं विलोमतः जप्त्वा 2 लक्षवारं जप्त्वा ब्रह्मास्त्रं भवति तेन अभिमन्त्रितेन ब्रह्म शकुंशते यत् वेदेषु संहितायां मंत्राः सन्ति गच्छा मित्रान् प्रपद्यस्व मामीशाङ्कं जनोच्छिषः इत्यादिवत् कश्चित् तेजस्वी ब्राह्मणः जगतीं ध्वसितुम् अपि शक्नोति सृजत्यशेषरक्षार्थं प्रजापति पितृब्रह्म देवेभ्यश्च तथा तथा दिव्यो नानाविधाकारः समुदैत्यस्त्ररूपवान् तेषां प्रजापतीनां प्राजापत्यस्त्रं पितॄणां ब्रह्म इत्यादीनां तत्तत् तेषाम् अनुरूपान् अस्त्रान् समुदैत्य ब्रह्मदेवर्षि राजर्षिषु अपि मन्त्रमयात्मसु अनुव्याहारशापादि रूपेण अवतिष्ठते अनुव्याहारः अनुग्रहादि अनुग्रह व्यापार शाप इत्यादि निग्रह अनुग्रहादि रूपेण स भगवान् सुदर्शनः
एषु ब्रह्मेषु देवर्षिषु राजर्षिषु मंत्रमयेषु मंत्रमयात्मसु सह अनुग्रहाय और शाप निग्रह शापानुग्रह सामर्थ्य रूपेण अपि तिष्ठति। शोभनम् अनुवादः ईदृशः एव स्यात्। अनुवादः तदेव पदसंगतिः वरदान और शाप रूप में प्रकट होते हैं। न तदस्ति पृथिव्यां वा ये अत्र लिखितं ब्रह्मज्ञानाम् आत्मज्ञानिनां भावितात्मानां येषां शापोऽपि अनुग्रहः भवति। शापानुग्रह सत्य शापे अकृतात्मनाम् अनात्मज्ञानाम् अनुग्रहः अपि शापतुल्यः। दशरथ महाराजस्य पे शाप में अनुग्रह एव भवति। तत्र वसिष्ठस्यापि भवति। वसिष्ठस्यापि भवति। वसिष्ठः शब्दः यत् त्वं पुरोहितः भविष्यति, पंडितः पुरोहितः भविष्यति, पौरोहित्यं गर्हितं मन्यते ब्राह्मणेषु। भागवती वर्तते न, भागवती वर्तते गर्हितम् इति गर्हितं पौरोहित्यम् अधिगर्हितं। तदानीं ब्रह्मणाः हिरण्यगर्भेण ब्रह्मणा आश्वस्तः यत् पुरोहितः सन्नपि भगवान् रामः तत्र राघवानाम् इक्ष्वाकूणां वंशे उत्पत्स्यति, त्वं तस्य तव भगवतः रामस्य गुरुत्वं भविष्यति, तेन भगवतः सन्निधेः साक्षात्कारश्च तव भविष्यति, तेन शापेऽपि अनुग्रहः। अन्यत् किमासीत्? दशरथस्य शापः क्षयं दशरथे इति पृच्छ्यते। अन्तकाले बहवः मुनयः यावदायुः भगवतः रामम् आरिराधिषन्ति, किन्तु अन्ते विस्मारयन्ति। सर्वान्ते भगवतः रामस्य स्मरणं न भवति। दशरथः क्षयं दशरथे, सर्वो जनाः दशरथसदृशं क्षयम् इच्छन्ति। निग्रहे नुग्रहे वापि यत्रायं न तदस्ति पृथिव्यां वा दिवि वा मुनिसत्तमा, निग्रहे नुग्रहे वापि यत्रायं नैव साधनम्। तो संपूर्णे भूमंडले निग्रहे अनुग्रहे वा अनेन भगवतः संकल्पात्मकस्य सुदर्शनस्य व्यतिरिक्तम् अन्यत् किमपि साधनं नास्ति। यतो हि सर्वेषाम् एव अस्त्रादीनां शापानुग्रह सामर्थ्यस्य ततः एव निर्गमः भवति। तस्मिन्नेव प्रविलीयन्ते। सर्वादे प्रथमे द्वितीये वा अध्याये एवं लिखितं, सर्वाणि अस्त्राणि शस्त्राणि तस्मिन्नेव सुदर्शने अंतर्भाव्यन्ते, किं प्रविलीयन्ते। प्रमाणव्यूह एतावान् अर्थाकारो निरदर्शितः, सुदर्शनस्य देवस्य शब्दाकारमथो शृणु। इदानीम् अर्थाकारः प्रमाणव्यूहः यत् प्रोक्तं, व्यष्टिप्रमाणं समष्टिप्रमाणं तत्र सर्वत्र प्रमाणादीनाम् आधारभूतं सुदर्शनम् एव तावत् प्रमाणसुदर्शनम् इति नाम एव सुदर्शनस्य प्रकारान्तरः प्रमाणसुदर्शनम् इति प्रोक्तं। तत् आसीत् अर्धाकारः प्रमाणम्। इदानीं सुदर्शनस्य देवस्य शब्दाकारमयः प्रमाणम् एकादशमेऽध्याये मीमांस्यते। ओम विष्णुं वासुकिरीटाङ्गदवलययुगा कल्पहारोदराङ्घ्रिं श्रोणी वक्षोसुभूषा मणिमुकुटमहाकुण्डलामण्डिताङ्गं हस्तोद्यत्शङ्खचक्राम्बुजगदमलं पीतकौशेयवासो विद्युद्भाभासमानं दिनकरसदृशं पदमसंस्थं नमामि। नारायण प्रणमामि।